मा कुरु गर्वं मा कुरु दर्पं मा कुरु गर्वं मा भव माली मालय सर्वं मा भव माली मालय सर्वं मा भज दैन्यं मा भज शोकं मा भज दैन्यं मा भज शोकं मुदितमना भव मोदय लोकं मुदितमना भव मोदय लोकं मा कुरु दर्पं मा कुरु गर्वम्। मा वद मिथ्या मा वद व्यर्थं मा वद मिथ्या मा वद व्यर्थं न चल कुमार्गे न कुरु अनर्थं न चल कुमार्गे न कुरु अनर्थं पाहि अनाथं पालय दीनं पाहि अनाथं पालय दीनं लालय जननी जनकविहीनं लालय जननी जनकविहीनं मा कुरु दर्पं मा कुरु गर्वम्। तनयं पाठय तनया पाठय तनयं पाठय तनया पाठय शिक्षय सुगुणं कुगुणं वारय शिक्षय सुगुणं कुगुणं वारय कुरु उपकारं कुरु उद्धारं कुरु उपकारं कुरु उद्धारम् अपनय भारं त्यज अपकारम् अपनय भारं त्यज अपकारम् मा कुरु दर्पं मा कुरु गर्वम्। मा पिब मा
धन्यवादः सर्वेभ्यः। विशाल महोदय नमो नमः। नमो नमः भगिनी। भवतां महोदय अद्य तु कक्षा संख्या न्यूनं सञ्जातं। कक्षा तु न्यूना एव भविष्यति, चिन्ता नास्ति, ये सन्ति ते पठिष्यन्ति। अस्तु, भवत्सु यदि एकः अपि आगमिष्यति तथापि कक्षा चलिष्यति। 25दिनाङ्कपर्यन्तम् अस्माकं कक्षा अस्ति, तर्हि एकः अपि कक्षायां भविष्यति तथापि अहं पाठयिष्यामि। अस्तु, इदानीं वयं बहु सुन्दरं गीतं श्रुतवन्तः। गीतस्य अर्थं भवन्तः ज्ञातवन्तः खलु? आप लोगों को गीत का अर्थ समझ में आया? मा कुरु दर्पं मा कुरु गर्वम्। अस्तु, एकवारं वयं सर्वप्रथमं गतदिवसे पठितबिन्दूनाम् अभ्यासं कृत्वा कक्षायाम् अग्रे पठिष्यामः। सर्वप्रथमं वयं गतदिवसे किं किं पठितवन्तः तेषाम् एकवारम् अभ्यासं करिष्यामः। अस्तु, गतदिवसे वयं तृतीयाविभक्त्याः अभ्यासं कृतवन्तः। भवन्तः ध्यानपूर्वकं पश्यन्तु। यथा बालः दण्डेन ताडयति, दण्डः दण्डेन। बालः चषकः पिबति, बालकः चषकेन पिबति, चषकः चषकेन। सा हस्तेन भोजनं करोति, हस्तः हस्तेन। बालिका कन्दुकेन क्रीडति, कन्दुकः कन्दुकेन। हस्तः हस्तेन, दण्डेन दण्डः दण्डेन। अहं हस्तेन लिखामि, अहं पुस्तकेन पठामि। अस्तु, एवं अकारान्त जो शब्द उनमें एन इति योजयित्वा भवन्तः अपि वाक्यं वक्तुं शक्नुवन्ति। अत्र भवन्तः वदन्तु, शिक्षकः केन ताडयति? शिक्षकः केन ताडयति? शिक्षकः दण्डेन ताडयति। शिक्षकः दण्डेन ताडयति। ताडयति। आप लोगों को स्क्रीन दिखाई दे रही है सभी को? आं महोदय। अस्तु, बालकः केन दुग्धं पिबति? बालकः चमसेन दुग्धं पिबति। बालकः चमसेन दुग्धं पिबति। अस्तु, अत्र हस्तः अस्ति, सुधाखण्डः अस्ति। शिक्षकः केन लिखति? शिक्षकः केन लिखति? सुधाखण्डेन लिखति। शिक्षकः सुधाखण्डेन लिखति। बालकः जलं पिबति, चषकः अस्ति अत्र। बालकः केन जलं पिबति? बालिका चषकेन जलं पिबति। बालकः चषकेन जलं पिबति, चषकः चषकेन। अस्तु, रमेशः अस्ति, रमेशः हस्तः ददाति। वाक्यं वदन्तु, रमेशः हस्तेन ददाति। रमेशः दन्तकूर्चः दन्तधावनं करोति। रमेशः दन्तकूर्चेन दन्तधावनं करोति। रमेशः फेनकं स्नानं करोति। रमेशः फेनकेन स्नानं करोति। फेनकम साबुन, साबुन को संस्कृत में फेनकम कहते हैं। साबुन। फेनकम फेनकेन। रमेशः वाहनं गच्छति। रमेशः वाहनेन गच्छति। रमेशः कन्दुकः क्रीडति।
रमेशः रमेशः कन्दुकेन क्रीडति अस्तु रमेशः उपनेत्रं पश्यति उपने रमेशः उपनेत्रेण पश्यति उपनेत्रेण पश्यति बहु उत्तमम् एवं वयं प्रयोगं कर्तुं शक्नुमः इदानीं पश्यन्तु सः छुरिकया कर्तयति सः छुरिकया कर्तयति युवकः द्विचक्रिकया गच्छति द्विचक्रिकया सा पत्रिकया नौकां करोति पत्रिका से नौका बनाती है ना तो पत्रिकया बालिका नासिकया जिघ्रति नासिकया अस्तु रमेशः द्विचक्रिका गच्छति रमेशः द्विचक्रिकया गच्छति रमेशः मापिका मापयति रमेशः मापिकया मापयति तो मापिकया रमेशः नासिकया जिघ्रति अस्तु गिरिजा भगिनी रमेश गिरिजा भगिनी वदिष्यति रमेशः आम् महोदय। स्थालिका आनयति रमेशः स्थालिकया आनयति अस्तु रमेशः माला अलङ्करोति रमेशः रमेशः मालया अलङ्करोति रमेशः शिला निर्माति रमेशः शिलया निर्माति शिला शिलया माला मालया स्थालिकया एवं वयं प्रयोगं कर्तुं कूपी अस्ति बालिका कूपी जलं पिबति बालिका कूप्या जलं पिबति कूप्या एषा अंकनी चित्रं लिखति अंकन्या चित्रं लिखति सः द्रोणी जलम् आनयति द्रोण्या सः लेखनी लिखति लेखन्या अस्तु रमेशः कर्तरी कर्तयति कर्तर्या कर्तयति कर्व्या परिवेशयति अंगुल्या दर्शयति दूरवाण्या शृणोति मार्जन्या मार्जयति मार्जयति अस्तु पुनः अत्र पश्यन्तु लक्ष्मणः रामेण सह गच्छति सह के योग में तृतीय विभक्ति हो जाती है रमेशः केन सह गच्छति रमेशः रामेण सह गच्छति पिता पुत्र जी बिना के योग में भी तृतीया लगती है हाँ बिना के योग में सह के योग में भी तृतीया लगती है पिता पुत्र के साथ खेलते हैं पिता पुत्रेण सह क्रीडति पिता केन सह क्रीडति पिता पुत्रेण सह क्रीडति सा सख्या सह संभाषणं करोति सखी सख्या सह भगिन्या सह पश्यति एतेषाम् अभ्यासं वयं गतदिवसे कृतवन्तः अस्तु इदानीं महोदय वयम् अग्रे चलामः सः अस्य योगे अपि तृतीया विभक्ति भवति विना अस्य योगे अपि तृतीया विभक्ति भवति मीनः जलेन विना न जीवति वाहनं तैलेन विना न चलति तैलं तैलेन विना माता पुत्रेण विना भोजनं न करोति पुत्रः पुत्रेण विना मानवः वृक्षेण विना न जीवति वृक्षः वृक्षेण अस्तु इदानीं वयम् अद्य भविष्यकालस्य प्रयोगं करिष्यामः भवन्तः ध्यानपूर्वकं शृण्वन्तु बालकः पठति बालकः पठिष्यति बालक पढ़ेगा इसको हम लोग क्या कहेंगे बालकः पठिष्यति बालकः भविष्यकाल पठिष्यति भविष्यकाल अस्तु अहं पठिष्यामि इदानीम् अहं स्वकीय स्वदिवसस्य दिनचर्यां श्रावयिष्यामि मैं आपको कल की दिनचर्या सुनाऊंगा मैं कल सुबह से शाम तक क्या करूंगा
अस्तु, तो खुद के लिए मी लगाते हैं, दूसरों के लिए ती लगाते हैं, ये आपने पूर्व में भी समझ लिया है। अहम प्रातः स्वः, स्वः कः वासरः अस्ति, स्वः सोमवासरः स्वा सोमवासरः अस्ति। अस्तु, शृण्वन्तु। अहं श्वः प्रातःकाले 5 उत्थास्यामि, प्रातः 5 उत्थास्यामि। तत्पश्चात् अहं दन्तधावनं करिष्यामि, तत्पश्चात् स्नानादिक्रियां करिष्यामि, किञ्चित् बहिः भ्रमिष्यामि, भ्रमणं करिष्यामि, भ्रमिष्यामि दोनों प्रकार से बोल। तत्पश्चात् गृहम् आगमिष्यामि, गृहम् आगमिष्यामि, गृहे आगत्य स्नानं करिष्यामि, पूजा अर्चनां करिष्यामि, तदनन्तरं ध्यानं करिष्यामि, अल्पाहारं स्वीकरिष्यामि, जलं पास्यामि, भोजनं खादिष्यामि, किञ्चित् क्रीडामपि करिष्यामि। पुनः 10 विद्यालये गमिष्यामि, विद्यालये गत्वा तत्र कार्याणि करिष्यामि, तत्र कार्यं कृत्वा पुनः गृहम् आगमिष्यामि, गृहे आगत्य किंचित विश्रामं करिष्यामि, संगीतं श्रोष्यामि, सुनूंगा को क्या कहेंगे हम लोग, श्रोष्यामि, शृणोमि श्रोष्यामि, संगीतं श्रोष्यामि, किंचित कालं विश्रामं स्वीकरिष्यामि, भोजनं खादिष्यामि, रात्रिकाले कक्षायाम् आगमिष्यामि, ईश्वरं स्मरिष्यामि, अत्र पाठयिष्यामि, पाठनानन्तरं शयनं करिष्यामि। एषा अस्ति मम स्वदिवसस्य दिनचर्या। अत्र भवन्तः भविष्यकालस्य प्रयोगं कर्तुं शक्नुवन्ति। तर्हि एकवारं भवन्तः अभ्यासं कुर्वन्तु। पठति पठिष्यति, बालकः अद्य पठति, बालकः श्वः पठिष्यति, बालकः अद्य भोजनं खादति, बालकः श्वः भोजनं खादिष्यति। तर्हि खादति खादिष्यति, क्रीडति क्रीडिष्यति, पतति पतिष्यति, नयति पश्यति नयति नेष्यति, नति नेष्यति नेष्यति, पिबति पास्यति, पास्यति लिखति लेखिष्यति। लेखिष्यति अस्तु, लिखूंगा लेखिष्यति, मैं लिखूंगा लेखिष्यामि। गच्छति गमिष्यति, मिलति मेलिष्यति, ददाति दास्यति, पृच्छति प्रक्षति, त्यजति त्यक्षति, स्मरति स्मरिष्यति। भवन्तः श्वः किं किं करिष्यन्ति, एकमेकं वाक्यं वदन्तु। यथा अहं श्वः विद्यालयं गमिष्यामि, अहं श्वः पाठं पठिष्यामि, अहं श्वः भोजनं करिष्यामि। एकमेकं वाक्यं वदन्तु, भिन्नं भिन्नं वाक्यं भवेत्। एकमेकं वाक्यं चिन्तयन्तु सर्वे। अहम् एकमेकं प्रारम्भतः पृच्छामि। अंजलि कुशवाहा, भवती श्वः किं करिष्यति आगामी दिवसे? अंजलि कुशवाहा भगिनी। अहं श्वः पूजां करोमि। पूजां करिष्यामि। अद्य पूजां करोमि, करिष्यामि। श्वः पूजां करिष्यामि। आम् आम्। श्वः कति वादने पूजां करिष्यति भवती? अहम् 8 पूजां करिष्यामि। अस्तु, उत्तमं। देवभार्गव महोदय, भवान् श्वः किं करिष्यति? देवभार्गव महोदय। अस्तु, गिरिजा गहलोत भगिनी, भवती श्वः किं किं करिष्यति? वाक्यानि वदन्तु। अहं श्वः गीताभ्यासं करिष्यामि। अस्तु, इतोपि? किरण कुमावत। तत्पश्चात् अहं पूजां करिष्यामि।
उत्तमम्। किरण कुमावत भवती श्वः किं किं करिष्यति? कोमल सेवालिया, कोमल भगिनी भवती अपि एकं वाक्यं वदतु। कोमल भगिनी, अस्तु। मनोज, मनोज महोदय, आम्। नमो नमः महोदय। नमो नमः भ्राता। अहम् अहं दानं दास्यति। दास्यामि, अहं स्व दानं दास्यति। अहम स्वदानम दास्यामि ना। रमेश दास्यति, दूसरा है तो दास्यति, अगर अपन खुद करेंगे तो दास्यामि, अहम दानम दास्यामि। अस्तु। मीनाक्षी, मीना, दास्यति। आरक्षिका भगिनी, आम् भवती किं करिष्यति? अहं भोजनं ग्रन्थं पठिष्यति पठिष्यामि न, अहं ग्रन्थं पठिष्यामि। पठिष्यामि। अस्तु। निशि अरोरा भगिनी, जी महोदय। भवती श्वः किं किं अहं करिष्यति? श्वः दिल्लीनगरतः जयपुरं गमिष्यामि। आम्, उत्तमं। तत्पश्चात् तत्पश्चात् अहं जयपुरनगरे पाठं करिष्यामि। पाठं पठिष्यामि। अस्तु, बहु उत्तमम्। पवन मदान महोदय, भवान् किं किं करिष्यति श्वः? पवन महाभाग, आं वदतु। अहम् अहं प्रातः 6 वादने उत्थास्यामि। जी महोदय। आमां, जी जी। वदतु वदतु। अहम् अहं प्रातः 6 वादने उत्थाय उत्थास्यामि, उत्थास्यामि। उत्थास्यामि आम्, उत्थास्यामि। अस्तु। तत्पश्चात् अहं 6:30 दन्तधावनं करिष्यामि। उत्तमम्। तदनन्तरम् अहं बालकैः सह आम्, किञ्चित् फलं विहारं, क्रीडा क्रीडां क्रीडास्यामि। क्रीडिष्यामि इसको क्रीडिष्यामि न, क्रीडिष्यामि। क्रीडिष्यति, क्रीडिष्यामि। जी जी। तदनन्तरम् अहं 9 वादने कार्यालयं गमिष्यामि। उत्तमम्। अस्तु। संध्याकाले 5 वादने कार्यालयतः अहं गृहम् आगमिष्यामि। उत्तमम्। अस्तु। भवन्तः सर्वे दिनचर्यां लिखन्तु, श्वः भवन्तः किं किं करिष्यन्ति। अस्तु महोदय। प्रिया कुमावत आं भगिनी, महोदय। प्रिया कुमावत अस्तु। भगिनी, भवती श्वः किं किं करिष्यति, एकं वाक्यं वदतु। आम् महोदय। श्वः वयं सर्वे जनाः पुनः कक्षायाम् आगमिष्यामः। अस्तु। शिवेन्द्र सिंह, एकं वाक्यं वदन्तु, श्वः भवान् किं करिष्यति। अस्तु। वसुदेव कुटुम्बकम् अस्ति कक्षायां, भवती श्वः किं किं करिष्यति। वसुदेव कुटुम्बकम्, अस्तु। सम्भवतः मम ध्वनिं न शृणोति। अस्तु। एवं प्रकारेण वयं
अस्माकं भविष्यकालस्य दिनचर्यां वक्तुं शक्नुमः। भविष्यकालस्य वाक्यानाम् अभ्यासं कर्तुं महोदय अहं वदिष्यामि। आं महोदय वदतु अहं वदिष्यामि। वदतु। अहं श्वः पञ्चवादने उत्थास्यामि। उत्तमं। तत्पश्चात् सार्धपञ्चवादने दन्तधावनं करिष्यामि। आम्। तत्पश्चात् सार्धवादनातः अष्टवादनपर्यन्तं पठिष्यामि। उत्तमं। रात्रकाले 8 समापन कक्षां करिष्यामि। उत्तमम्। अस्तु। 11 शयनं करिष्यामि। उत्तमं। धन्यवादः। इदानीं भवन्तः पश्यन्तु। स्मरति स्मरिष्यति, करोति करिष्यति, शृणोति श्रोष्यति, जानाति ज्ञास्यति, पश्यति द्रक्ष्यति, पृच्छति प्रक्ष्यति। अहम प्रश्नं पृच्छामि और पूछूंगा, अहम प्रश्नं प्रक्ष्यामि। यह थोड़ा सा परिवर्तन हो जाता है, उसको ध्यान से देखना है ना। जानाति का ज्ञास्यति, पश्यति का द्रक्ष्यति। अहम स्वः चलचित्रं द्रक्ष्यामि, अहम इदानीं चलचित्रं पश्यामि, अहम स्वः चलचित्रं द्रक्ष्यामि, पश्यामि द्रक्ष्यामि। उपविशति उपवेक्ष्यामि, उत्तिष्ठति उत्थास्यामि। अस्तु। एवं प्रकारेण वयं भविष्यकालस्य अस्माकं दिनचर्यां वक्तुम्। इदानीम् अहम् एकां कथां श्रावयिष्यामि, भवन्तः ध्यानपूर्वकं शृण्वन्तु। अस्तु। एकः निर्धनः आसीत्। सः एकस्य धनिकस्य गृहे सेवाकार्यं कृतवान्। तत्र सः एकदा कुम्भमध्ये घृतं स्वीकृत्य किञ्चित् कारणेन अन्यं ग्रामं प्रति गतवान्। मार्गे सः परिश्रान्तः सञ्जातः। सः एकस्य वटवृक्षस्य अधः उपविश्य किञ्चित् चिन्तनं कृतवान्। तस्य स्वामी सः धनिकः पृष्ठे पृष्ठे आगतवान्। सः निर्धनः एवं चिन्तनं करोति। शृण्वन्तु ध्यानपूर्वकम्। अहम् इदानीं गत्वा सर्वप्रथमम् इदं सम्पूर्णं घृतं विक्रेष्यामि। किं करिष्यामि? सम्पूर्णं घृतं। घृतं जानन्ति न भवन्तः? घी। घृतं विक्रेष्यामि। घृतस्य विक्रयानन्तरं मम पार्श्वे धनम् आगमिष्यति। तेन धनेन अहम् एकाम् अजां क्रेष्यामि। विक्रेष्यामि बेचूंगा, क्रेष्यामि खरीदूंगा। अजायाः पालनं करिष्यामि। तत्पश्चात् एकाम् इतोपि अजां क्रेष्यामि। मम पार्श्वे बह्व्यः अजाः भविष्यन्ति, अजाएं हो जाएंगी। तासां सर्वाम् अजानां विक्रयणं कृत्वा अहं धेनुं क्रेष्यामि। तस्याः धेनोः दुग्धं विक्रेष्यामि। पुनः इतोपि धेनुं क्रेष्यामि। दुग्धस्य विक्रयणं करिष्यामि। एवं प्रकारेण मम पार्श्वे बह्व्यः धेनवः भविष्यन्ति। दुग्धविक्रयणेन मम पार्श्वे बहुधनम् आगमिष्यति। तेन धनेन अहं भवनं निर्मास्यामि, सुन्दरं भवनं निर्मास्यामि। बहु सुन्दरं मम भवनं दृष्ट्वा, मां धनिकं दृष्ट्वा कोऽपि धनिकः स्वपुत्र्याः विवाहः मया सह करिष्यति। कोऽपि धनिकः आगत्य किं करिष्यति? स्वपुत्र्याः विवाहः मया सह करिष्यति। तत्पश्चात्
अहम गृहस्थाश्रमे आनंदम स्वीकरिष्यामि। गृहस्थाश्रमे मम पुत्रः भविष्यति। अहम पुस्तकं पठिष्यामि। यदि मम पुत्रः कोलाहलं करिष्यति चेत् अहं तस्य जननीं वदिष्यामि, तव पुत्रं स्वीकरोतु, एषः कोलाहलं करोति। परन्तु यदि सा मम वार्तां न श्रोष्यति चेत् अहं पुत्रस्योपरि तस्य उपरि पादप्रहारं करिष्यामि। पुत्रस्योपरि किं करिष्यामि? पादप्रहारं करिष्यामि। पादप्रहारम्। एवं चिन्तयित्वा सः निर्धनः सेवकः, सः सेवकः बहु शीघ्रतया पादप्रहारम् अकरोत्। सः तत्र दिवास्वप्नं पश्यति स्म, वो दिवास्वप्न देख रहा था वट के नीचे। सः पादप्रहारम् अकरोत्, तेन तस्य घृतस्य यः कुंभः आसीत् सः भग्नः अभवत्, वह घड़ा फूट गया। संपूर्णं घृतं तत्रैव परिसृतः, वो पूरा जितना भी उसमें घी था वो यहाँ पर क्या हो गया? फैल गया। एवं तस्य स्वामी पृष्ठे पृष्ठे आगच्छति, सः पश्यति, रे मूर्ख, त्वं किं कृतवान्? मम संपूर्णं घृतम् अत्रैव प्रसारितवान्। स उक्तवान् सेवक, हो स्वामी, अरे तव तु केवलं घृतमेव नष्टं, मम तु संपूर्णं जीवनमेव नष्टम्। अहं तु बहु दिनं चिन्तितवान्, तव तु केवलं घृतमेव गतं, मम तु संपूर्णं जीवनमेव नष्टम्। अस्तु, कथायाः अर्थं ज्ञातवन्तः खलु? आप लोगों को कहानी समझ में आई? अस्तु अस्तु। तो इदानीं वयम् अस्यां कथायां बहुवचनस्य क्षम्यतां भविष्यकालस्य प्रयोगं कृतवन्तः। अहं करिष्यामि, अहम् एवं भविष्यामि, मैं ये हो जाऊँगा। अस्तु, भूतकालस्य अपि किञ्चित् अभ्यासं वयं कृतवन्तः कथायां। भवन्तः अपि कथानां लेखनं कुर्वन्तु। इदानीं भवन्तः भूतकालस्य प्रयोगं ज्ञातवन्तः, भविष्यकालस्य अपि ज्ञातवन्तः। एकवचने बहुवचने परिवर्तनं भवति एवमपि जानन्तु। बालकः पठिष्यति, बालकाः पठिष्यन्ति। पठिष्यति जैसे गच्छति गच्छन्ति, वैसे पठिष्यति पठिष्यन्ति। खादिष्यति खादिष्यन्ति। बालकाः पठिष्यन्ति, बालकाः गमिष्यन्ति, बालकाः लेखिष्यन्ति। अहं गमिष्यामि, वयं गमिष्यामः, गमिष्यामि गमिष्यामः। वयं जलं पास्यामः। श्यामः, श्यामी की जगह श्यामः लगा देंगे बहुवचन में, उत्तम पुरुष में। अहं वदामि, वयं वदिष्यामः। अस्तु, तर्हि भवन्तः अपि एवं प्रयासं कुर्वन्तु। किञ्चित् अग्रे चलामः। इदानीं पश्यन्तु, बालिका शालां गच्छति, अनन्तरं बालिका शालां गच्छति, अनन्तरं पठति। बालिका शालां गत्वा पठति। बालिका शालां गत्वा पठति। युवकः भोजनं करोति, अनन्तरं निद्रां करोति। युवकः भोजनं करोति, अनन्तरं निद्रां करोति। युवकः भोजनं कृत्वा निद्रां करोति। युवकः भोजनं कृत्वा निद्रां करोति। युवकः किं कृत्वा निद्रां करोति? युवकः भोजनं कृत्वा निद्रां करोति। बालिका कुत्र गत्वा पाठं? बालिका शालां गत्वा पठति। शाला अस्तु है ना। बालकः क्रीडति, अनन्तरं पिबति। बालकः क्रीडित्वा जलं पिबति। बालकः किं कृत्वा जलं पिबति? बालकः क्रीडित्वा जलं पिबति।
सा पठति अनन्तरं लिखति, सा पठित्वा लिखति। सा किं कृत्वा लिखति? सा पठित्वा सा पठित्वा लिखति। लिखति। अस्तु, तर्हि पठति पठित्वा, गच्छति गत्वा, लिखति लिखित्वा, हसति हसित्वा। अस्तु, अत्र वयम् इतोपि उदाहरणं ज्ञास्यामः। अहं सम्भाषणस्य एतत् पत्रं समूहे प्रेषितवान्। मैंने ये पत्र आपके समूह में भेजा है, तो यहाँ आपको ये पूरे प्रयोग मिलेंगे। मैं कक्षा में सभी का तो अभ्यास नहीं करवा पाऊंगा, परंतु इसमें आपको ये पूरे मिलेंगे, एक वचन के, बहुवचन के, जैसे भविष्य काल के ये महोदय, तो ये एक वचन, और खादिष्यति खादिष्यामि, से आपको सभी धातुओं के ये मिलेंगे। तो तथैव अत्र अक्त्वा प्रत्ययस्य अस्ति। आम्, वदतु। भवान् कस्य समूहं प्रेषितवान्? सम्भाषण वर्ग समूहे। न महोदय, न आगच्छत्। भवती नास्ति वा समूहे? महोदय, एकः वर्गः अस्ति, भाषाबोधवर्गः, सम्भाषण तत् वर्ग। प्रेषयन्तु। अस्तु, अहम् अद्य पुनः प्रेषयिष्यामि। अस्तु, आज मैं दोबारा भेज दूंगा उसमें, अगर आप लोगों भाषा बोध वर्ग में मैं जुड़ा नहीं हूँ। तो भवन्तः अत्र पश्यन्तु, खादति खादित्वा, क्रीडति क्रीडित्वा, तरति तरित्वा, धावति धावित्वा, दौड़ करके, है ना, चलति चल करके चलित्वा, पतति पतित्वा, धरति धरित्वा, स्मरति स्मृत्वा, हसति हसित्वा, अटति अटित्वा। एवं अत्र सर्वेषां धातूनाम् अक्त्वा प्रत्ययेन सह प्रयोगः वर्तते। अस्तु महोदय, सर्वेषां धातु भवान् मम पार्श्वे प्रेषयन्तु, अहं भाषाबोधवर्गमध्ये प्रेषयिष्यामि। अस्तु, अहं प्रेषयामि। इदानीं भवन्तः मम शृण्वन्तु। अहं प्रेषयिष्यामि, शृण्वन्तु इदानीम्। अहं भोजनं करोमि जलं पिबामि। अहं भोजनं कृत्वा जलं पिबामि। अहं जलं पिबामि पाठं पठामि। अहं जलं पीत्वा पाठं पठामि। अहं पाठं पठामि निबन्धं लिखामि। अहं पाठं पठित्वा निबन्धं लिखामि। अहं विद्यालयं गच्छामि, तत्र पाठयामि। अहं विद्यालयं गत्वा तत्र पाठयामि। अहं प्रातः पाठं पठित्वा, लेखं लिखित्वा, भोजनं कृत्वा, जलं पीत्वा, विद्यालयं गत्वा, संगीतं श्रुत्वा, किञ्चित् निबन्धं लिखित्वा पुनः गृहम् आगमिष्यामि। अस्तु, भवन्तः किं किं कृत्वा किं किं कुर्वन्ति? एकमेकं वाक्यं वदन्तु सर्वे। किं किं कृत्वा किं किं कुर्वन्ति? यथा अहं जलं पीत्वा भोजनं करोमि, अहं भोजनं कृत्वा शयनं करोमि। अहं वदामि। आं, वदतु। अहं कार्यालयं गच्छति, कार्यं करोति। अहं कार्यालयं गत्वा कार्यं करोमि। अहं कार्यालयं गत्वा कार्यं करोमि। सीधा वाक्य बोलो आप, है ना, कार्यालयं गत्वा कार्यं करोमि। आमाम्। अस्तु, अहं पाठं पठित्वा अनन्तरं पाठं पठित्वा निद्रां स्वीकरोमि। अस्तु, देवभार्गव अहं सम्भाषणस्य कक्षां कृत्वा भोजनं करोमि। बहु उत्तमं। देवभार्गव महोदय, भवान् किं कृत्वा किं करोति? अहम् अष्टवादनतः संस्कृतसम्भाषण कक्षायां स्वीकरोमि। किं तत्पश्चात् भोजनं सम्भाषणस्य अभ्यासं कृत्वा तत्पश्चात् भोजनं करोमि। उत्तमं। तत्पश्चात् भोजनं कृत्वा शयनं करोमि। आं, बहु उत्तमं। किरण कुमावत भगिनी, भवती किं कृत्वा किं किं करोति? वाक्यं वदतु, किरण कुमावत।
वाक्यं भवतः न अहम् श्रूयते। अध्यापकः पाठं पाठयित्वा प्रश्नं पृच्छति। अस्तु। मीनाक्षी मीना भगिनी भवती वदतु, किं भवती किं कृत्वा किं करिष्यति? मीनाक्षी मीना। महोदय अहं न जानामि। अस्तु, प्रयासं करोतु। अहं पाठं पठित्वा भोजनं करोमि। अक्त्वा प्रत्यय बोलते हैं। जब हम एक क्रिया को पूरा करके दूसरी क्रिया करते हैं तो पहली क्रिया के साथ हम अक्त्वा प्रत्यय लगाते हैं। तो जैसे ये धातु है ना, इनको हम क्रिया बोलते हैं, इसमें त्वा जोड़ देते हैं। जैसे खाद धातु में त्वा जोड़ने से क्या बन जाएगा? खादित्वा। क्रीड में क्रीडित्वा, यहाँ पर आपको दिखाई दे रहा होगा, अत्र भवति दृष्टुम शक्नोति। खादित्वा, क्रीडित्वा, तरति से तरित्वा, धावति से धावित्वा, चलति से चलित्वा, पतति से पतित्वा। ये जो धातुएं हैं ये इधर इंग्लिश में इनका अर्थ दिया गया है, तो इनमें ये प्रयोग करके बताया गया है। तो हम संभाषण में इन सभी का बहुत अभ्यास करते हैं, इन सब की आवश्यकता पड़ती है। इसलिए ये जो पत्र है इसको मैं आपके ग्रुप में भेज दूंगा, इसका आप लोग अच्छे से अभ्यास कर लीजिएगा। अत्वा प्रत्यय का और भूत वर्तमान काल भविष्य काल, एक वचन बहुवचन दोनों में। आज्ञा देने में एक वचन बहुवचन, भूतकाल एक वचन बहुवचन, जैसे खादितवान खादितवंतः। भूतकाल में पुल्लिंग और स्त्रीलिंग दोनों का प्रयोग होगा। और फिर ये अक्त्वा प्रत्यय। ये जो चार्ट है ये आपको एकदम कंठस्थ होना चाहिए पूरा, फिर आप लोग कहीं नहीं रुकेंगे संभाषण में। तो अक्त्वा प्रत्यय में हम लोग एक क्रिया को पूरा करके जब दूसरी क्रिया करते हैं तो पहली क्रिया के साथ अक्त्वा प्रत्यय लगाते हैं। यथा राम जाता है भोजन करता है, रामः गत्वा भोजनं करोति। अहम चलित्वा जलं पिबामि, बालकः पतित्वा पुनः उत्तिष्ठति। अस्तु, अवगतवती भवति। अवगच्छति, अवगच्छति मतलब समझती हो, और अवगतवती मतलब आपको समझ में आया, तो क्या कहेंगे? अवगतवती। तो मीनाक्षी मीना अवगतवती। भवती अवगतवती वा? आं महोदय। तो पुरुष से कहेंगे अवगतवान, भवान अवगतवान वा। पवन मदान महोदय भवान अवगतवान वा? आपको समझ में आया? पवन महोदय। जी जी महोदय, जी महोदय। अस्तु, अहम अवगतवान इति वदतु। अस्तु अहम अवगतवान्। अस्तु, शिवेन्द्र सिंह महोदय एकं वाक्यं वदतु अक्त्वा प्रत्ययस्य प्रयोगं कृत्वा। शिवेन्द्र सिंह। अस्तु, भवत्सु कोऽपि अक्त्वा प्रत्ययस्य प्रयोगं कृत्वा वाक्यं वदन्तु। अपनी स्वेच्छा से वाक्य बोलिए जिसमें अक्त्वा प्रत्यय का प्रयोग हो। जैसे अहम विद्यालयं गत्वा पाठं पठामि। अहं वदामि। वदतु वदतु भगिनी। अहं स्नानं कृत्वा पूजनं करोमि। अहं विद्यालयम् आगच्छामि। विश्वविद्यालयं गत्वा पठामि। समम्। अहं लिखित्वा पठामि। आं बहु उत्तमम्। लिखित्वा लेखनम्। अहं भोजनं कृत्वा जलं पिबामि। अस्तु, उत्तमम्, धन्यवादः। एवं प्रकारेण वयम् अक्त्वा प्रत्ययस्य प्रयोगं कुर्मः। अस्तु, अग्रे चलामः। इदानीं सम्बन्धानां ज्ञानं करिष्यामः। सर्वप्रथमः अस्ति पितामहः पितामही। अस्तु, पितामहः पितामही, अत्र मातामहः मातामही। पिता माता, पुत्रः पुत्र्यौ, अग्रजः अनुजः अनुजा अग्रजा। ध्यानपूर्वकं पश्यन्तु। अस्माकं ज्येष्ठभ्राता अस्माकम् अग्रजः भवति, यः ज्येष्ठः सः अग्रजः। अस्माकं लघुभ्राता अस्माकम् अनुजः भवति, तथैव अनुजा अग्रजा। ज्येष्ठा भगिनी अग्रजा भवति, लघु भगिनी अनुजा भवति। पिता माता भवन्तः जानन्ति एव। अस्माकं जनकस्य पिता पितामहः भवति, अस्माकं जनकस्य माता पितामही भवति। अस्माकं मातुः माता
अस्माकं मातामही भवति, अस्माकं मातुः पिता अस्माकं मातामहः भवति। ज्ञातवन्तः? सम्बन्धानां परिचयं भवन्तः कृतवन्तः। मातामहः, पितामहः, मातामही, पितामही। इदानीं वस्त्राणां परिचयं कुर्मः, ध्यानपूर्वकं पश्यन्तु। सर्वप्रथमम् अस्ति करांशुकं, कुर्ता। अस्य संस्कृतभाषायां किम् अस्ति? करांशुकं। किं वदामः? करांशुकं। स्क्रीन नहीं दिख रही है महोदय। स्क्रीन नहीं दिख रही किसी को भी? नहीं हमें दिखाई दे रही है। क्या दे रही है? आप एक बार लैपटॉप के वापस आ जाओ, आपको दिख जाएगी। रिजॉइन कर लो दोबारा, है ना। तत्पश्चात अस्ति धौत वस्त्रम, धोती। धोती को क्या बोलते हैं? धौत वस्त्रम। दुपट्टा उत्तरीयम अस्तु। पगड़ी उष्णीशम, उष्णीशम इत्युक्ते पगड़ी। प्रवारकः कोट, प्रवारकः। शर्ट युतकम, संस्कृत भाषायां किं नाम अस्ति? युतकम। पेंट ऊरुकम, अर्धोरुकम। भवन्तः वक्तुं शक्नुवन्ति अर्धोरुकम। पजामा पादांशुकम, लोअर नाइट पेंट इनकुम पादांशुकम इति वदामः। साड़ी वेष्टि ही, साड़ी को क्या बोल देते हैं? वेष्टि ही। साठिका भी बोल देते हैं, और ये धोती को भी वेष्टि बोल देते हैं। इस प्रकार की अगर साड़ी तो वो भी वेष्टि। अंतर्युतकम, अंतर्वस्त्रम। टाई को गलपट्टः, गलपट्टः। गलबन्धः। स्क्रीन न पश्यतु महोदय। स्क्रीन न दृश्यते वा? न दृश्यते। आम दर्शयामि। आप सभी को, केवल देव भार्गव महोदय आपको ही दिखाई नहीं दे रही, बाकी सबको दिखाई दे रही है। तो मैं आपको ऐसा करूँगा, नेट प्रॉब्लम। मैं ये जो फोटो है ना वस्त्र आदि, ये आपको इसमें भेज दूंगा समूह में, ना। समूह में होना आप? महोदय। अस्तु, हम तत्र प्रेषयिष्यामि। साटिका साड़ी। ब्लाउज इत्युक्ते कञ्चुकः, कञ्चुकः। और निचोलः, अर्धनिचोलः। महिला ज्ञातुं शक्नुवन्ति, तो निचोलः बोलते हैं फ्रॉक जो होती है। अर्धनिचोलः। उष्ण वस्त्रम, ठंडे में जो पहनते हैं उनको हम लोग बोलते हैं उष्ण वस्त्रम। प्रोंछः, प्रोंछ वस्त्रम अथवा प्रोंछः, टाउल को प्रोंछः। रुमाल इत्युक्ते करवस्त्रम, हाथ के जो मोजे हम पहनते हैं। हस्तकोशौ, पैर के मोजे को पादकोशौ, पादकोशौ, हस्तकोशौ। रेनकोट को बोलेंगे वृष्टियुतकम। किं वदिष्यामः? वृष्टियुतकम। अस्तु, इदानीं वर्णानां ज्ञानं करिष्यामः। सर्वप्रथमम् अस्ति श्वेतवर्णः। कीदृशः वर्णः? श्वेतवर्णः। श्वेतवर्णः। पुनः कः वर्णः? कृष्णवर्णः। कः वर्णः? कृष्णवर्णः। कृष्णवर्णः। तत्पश्चात् नीलवर्णः। नीला इत्युक्ते नीलवर्णः। तदनन्तरं रक्तवर्णः। कीदृशवर्णः? रक्तवर्णः। रक्तवर्णः। तत्पश्चात् पाटलवर्णः। तदनन्तरं हरितवर्णः। पीला इत्युक्ते पीतवर्णः। केशरवर्णः। श्यामवर्णः। धूसरवर्णः। भवन्तः ध्यानपूर्वकं पश्यन्तु। श्वेतवर्णः, कृष्णवर्णः, नीलवर्णः, रक्तवर्णः, पाटलवर्णः, हरितवर्णः, पीतवर्णः, केशरवर्णः, श्यामवर्णः, धूसरवर्णः। अस्तु, मधुररसः। मिष्ठान्नं रस कीदृश अस्ति? मिष्ठान्ने रस को संस्कृत में क्या बोलते हैं? मीठे रस को हम लोग क्या कहेंगे? मधुर रसः। अस्तु,
मरीचिका भवन्तः खादन्ति, तत्र कीदृशरसः अस्ति? कटुरसः। कीदृशरसः भवति? कटुरसः। कटुरसः। निम्बुकं जानन्ति भवन्तः? निम्बुके कीदृशरसः नींबू। भव? आम्लरसः। खट्टे को हम लोग क्या कहेंगे? आम्लरसः, आम्लरसः। है ना? अस्तु। लवणम् इत्युक्ते लवणरसः, लवणरसः। करेले नमक। तिक्तरसः, कड़वा इत्युक्ते तिक्तरसः। तिक्तरसः। ओ कदलीफलं भवन्ति, अपक्वकदलीफलं, बिना पके हुए कच्चे, तत्र कषायरसः। कीदृशरसः? कषायरसः। मधुररसः, कटुरसः, आम्लरसः, लवणरसः, तिक्तरसः, कषाय, एवमस्ति रसाणां परिचयः। अस्तु, पुनः सम्बन्धानाम् इतोपि परिचयं करिष्यामः। पितुः पिता पितामहः साम्बः वसुदेवः, साम्बस्य पितामहः वसुदेवः। साम्बः कः अस्ति? कृष्णस्य पुत्रः अस्ति साम्बः। तर्हि साम्बस्य पिता कः अस्ति? वसुदेवः। वसुदेवस्य, क्षम्यतां, साम्बस्य पिता कः अस्ति? कृष्णः। और कृष्णस्य पिता कः अस्ति? वसुदेवः। वसुदेवः। तर्हि साम्बस्य पितामहः कः? वसुदेवः। अस्तु। पितुः माता पितामही, पितुः माता पितामही, साम्बस्य पितामही देवकी। साम्बः कस्य पुत्र? साम्ब कृष्ण का पुत्र था, है ना? तो साम्ब की दादी कौन हुई? देवकी। भवन्तः जानन्ति देवकी वसुदेवः कृष्णस्य पिता माता। तर्हि साम्ब कृष्णस्य पुत्रः अस्ति, तो साम्बस्य पितामहः वसुदेवः, साम्बस्य पितामही देवकी। मातुः पिता मातामहः, साम्बस्य मातामहः उग्रसेनः। मातुः माता मातामही, अभिमन्योः मातामही देवकी। पुत्रस्य पुत्रः पौत्रः, पुत्र के पुत्र को संस्कृत में क्या बोलते हैं? पौत्रः। वसुदेवस्य पौत्रः कः? साम्बः। अस्तु। पुत्र्याः पुत्रः दौहित्रः, वसुदेवस्य दौहित्रः कः? अभिमन्युः। पुत्री के पुत्र को हम लोग संस्कृत में क्या कहेंगे? दौहित्रः। और पुत्र के पुत्र को पौत्रः। पुनः पश्यन्तु, भ्रातुः पत्नी भ्रातृजाया, भ्रातुः पत्नी का भ्रातृजाया। रेवती बलरामस्य पत्नी आसीत्, तर्हि कृष्णस्य भ्रातृजाया का? रेवती। कृष्णस्य भ्रातृजाया रेवती, भ्रातृजाया। पत्युः भ्राता देवरः, पति के भाई को देवरः कहते हैं। रुक्मिण्याः देवरः कः? बलरामः। बलरामः नहीं, वो तो रुक्मण्य देवरा या छोटे भाई को देवर कहते हैं। देवरी अस्ति बलराम रुक्मिणी। तो अत्र हम इतोपि चिन्तनं करिष्यामि, इसको और एक बार सोच के फिर बताऊंगा। पत्युः भगिनी ननांदा, ननद को संस्कृत में क्या बोलते हैं? ननांदा। रुक्मिण्याः ननांदा का सुभद्रा, रुक्मिणी की ननद कौन थी? सुभद्रा। पत्युः भगिनी, सुभद्रा कृष्णस्य भगिनी अस्ति। भगिन्याः पति आवुत्तः, जीजाजी। भगिनी के हम लोग जीजाजी बोलते हैं, संस्कृत भाषा में किं वदामः? आवुत्तः, आवुत्तः। यथा कृष्णस्य आवुत्तः कः? अर्जुनः। पत्न्याः भ्राता श्यालः, पत्न्याः भ्राता कः? श्यालः। श्यालः। अर्जुनस्य तरुणी पर्वता गए श्याल को बुद्धिदायक। आम्।
अर्जुनस्य श्यालः कः? कृष्णः। पितुः भ्राता पितृव्यः। सांबस्य पितृव्य कः? बलराम। पितृव्य पिताजी के भाई को हम लोग क्या कहेंगे? पितृव्य। जैसे चाचा ताऊ अंकल बोलते हैं संस्कृत भाषा में, पितृव्यः इति वयं वदामः। मातुः भ्राता मातुलः। मामा जी के संस्कृत भाषा में किं भवति? मातुलः। मातुलः। पितृव्यस्य पत्नी पितृव्या। ताई चाची सबको पितृव्य कहेंगे। मातुलस्य पत्नी मातुलानी। मामी मातुलानी। देवरस्य पत्नी याता। देवर की पत्नी को संस्कृत में याता कहते हैं। भगिन्याः पुत्रः भागिनेयः। भतीजे को भागिनेयः कहते हैं। भ्रात्रिया भी कहते हैं, भ्रात्रिया। हाँ माम, भ्रातृ जो है बोलते हैं। क्षम्यताम। बहन का पुत्र, अपना मतलब क्या लगेगा वो? भांजा। भांजा लगेगा, भांजा। भांजे को क्या कहेंगे? भागिनेयः। क्या कहेंगे? भागिनेयः। पुत्रस्य भार्या इष्णुषा। पुत्रस्य या भार्या भवति संस्कृत भाषायां तस्य नाम अस्ति इष्णुषा। अस्तु, पुनः एतेषां परिचयः एकवारं सामान्य परिचयं करिष्यामः, पुनः कक्षां समाप्तं करिष्यामः। पुत्र्याः पति जामाता, पत्न्याः पिता श्वशुरः, पत्युः पिता श्वशुरः, पत्न्याः माता श्वश्रुः, पत्युः माता श्वश्रुः। ससुर और सास, ससुर जी को श्वशुरः बोलते हैं और सास को श्वश्रुः संस्कृत में बोलते हैं। अस्तु, एवं वयं पठितवन्तः। समय अस्माकं सम्पूर्णः। श्वः वयं सम्बन्धानाम् इतोपि ज्ञानं कृत्वा अग्रे पठिष्यामः। भवन्तः अन्यान् अपि प्रेरयन्तु ये संस्कृतभाषां पठितुम् इच्छन्ति। पञ्चदिवसात्मकः कालः इतोपि अवशिष्यते। केवलं पञ्चदिवसात्मकः, अधिकाधिकं चतुर्दिवसात्मकः। 21, 22, 23, 24, 25 दिनांक तो समापन होगा। तो 4 दिन हो रहे। आप लोग और भी अगर आ सकते हैं तो सभी अच्छे से कक्षा में आइए। अब वर्तमान काल आगे और क्लास नहीं होगी। 25 तारीख तक है ना अपना, 5 से 25 तक का संभाषण शिविर था। तो 25 हमने अभी तक वर्तमान काल, भूतकाल, भविष्य तीनों के वाक्य देख लिए, काफ़ी कुछ चीज़ें समझ ली। अब 4 दिन में हम और भी अभ्यास करेंगे, नए नए अव्ययों का अभ्यास करेंगे और तुमुन प्रत्यय बचा है उसका अभ्यास करेंगे। तो जितना आप लोगों ने पढ़ा है उसको और दोबारा का रिविजन करेंगे। तो आप लोग प्रतिदिन कक्षा में आइएगा। फिर अगर भविष्य में कभी कक्षा होगी तो आप लोगों को अवश्य सूचित किया जाएगा। अस्तु, इदानीं वयं कल्याणमन्त्रं वदिष्यामः, तत्पश्चात् कक्षायाः विरामं करिष्यामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। अस्तु, धन्यवादः सर्वेभ्यः। श्वः पुनः मिलामः। नमो नमः।